कदापि जन्मक्षदिने तव प्रभो निमन्त्रितज्ञाति वधूमहेसुरा महानसस्त्वां सविधे निदायसा महानसादौ ववृते व्रजेश्वरी ततो भवण नियुक्तबालक प्रभीतिसङ्क्रन्दन सङ्कुलारवै विमिश्रमश्रावि भव समीपतः परिस्फुटद्धारु चटच्चटारवः चता ततस्तदाकर्णन सम्भ्रमश्रम प्रकम्पिवक्षो जभरा व्रजाङ्गनाः भवन्तमन्तर्द्रशुः समन्ततो विनिष्टतद्दारुणदारुमध्यगम् शिशोरहो किं किमभूदिति द्रुतं प्रधाव्यनन्दः पशुपाश्च भूसुराः भवन्तमालोक्य यशोदयादृतम् समाश्वसन्नश्रु जलार्द्रलोचनाः कस्को नु कौतस्कुतवेश विस्मयो विशङ्कटं यच्छकटं विपाटितं न कारणं किञ्चिदिहेति ते स्थिताः स्वनासिका दत्तकराः त्वदीक्षकाः कुमारकस्यास्य पयोदरार्तिनः प्ररोदने लोलपदाम्बुजाहतं मया मया दृष्टमनो विपर्यगात् इतिशते पालकबालका जगुः विया तदा किञ्चिदजानतामिदं कुमारकाणामतिदुर्घटं वचः भवत्प्रभावाविदुरैः इतीतं मनागिवाशङ्कयत दृष्टपूतनैः प्रवालताम्रं किमिदं पदं क्षतं सरोजरम्यौनु करौ विरोजितौ इति प्रसर्पत्करुणातरङ्गिताः त्वदङ्गमापस्पृशुः अङ्गना जनाः अये सुतं देहि जगत्पतेः कृपातरङ्ग पातात् परिपातमध्यमे इति स्म सङ्गृह्य पिता त्वदङ्गकम् मुहुर्मुहुः श्लिष्यति जातकण्टकः अनो निलीनः किल हन्तुमागतः सुरारिरेवं भवता विहिंसितः रजोऽपि नो दृष्टममुष्य तत्कथं सशुद्धसत्त्वे त्वयि लीनवान् ध्रुवं प्रपूजितैस्तत्र ततो द्विजातिभिर्विशेषतो लम्भितमङ्गलाशिषः व्रजं निजैर्बाल रसैर्विः मोहयन् മരുത്പ്പുരാദീഷ രുജാം ജഹി മേ നാരായണ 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 ನಾರಾಯಣ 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 ಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು